ओम मुनित्रयं नमस्कृत्य सुप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 57तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ अस्माभिः तत्र आकारान्तानां शब्दानां पठनम् आरब्धं। तत्रापि विश्वपा इति शब्दः, विश्वम्पात् इति विश्वपाः इति एतस्मिन् शब्दे तत्र द्वितीयाविभक्तेः नैव द्वितीयाविभक्तेः बहुवचने विश्वपः इति रूपं साधितं। तत्र आतो धातोः इति सूत्रमादाय विमर्शः च कृतः। आतो धातोः इत्यस्य सूत्रस्य तत्र अर्थः दृष्टः। आकारान्तः यः धातुः तदन्तस्य भस्य अङ्गस्य लोपः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। तदनन्तरं तत्र विश्वपा अस् इत्यवस्थायाम् अलोन्त्यस्य इत्यनेन अन्त्यस्य आकारस्य लोपः भवति। विश्वप अस्, विश्वपस् सस्यऋत्वे विसर्गे सति विश्वपः इति रूपं तत्र सिद्धं भवति। एवञ्च तृतीयाविभक्तेः एकवचने विश्वपा, विश्वपाभ्याम् इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः विश्वपा इति आकारान्तपुल्लिङ्गस्य साधितानि। तत्रैव मूले उक्तं यद् एवमेव शङ्खध्मा इत्यादीनि अपि रूपाणि भवन्ति। एवं खलु शङ्खं धमति, शङ्खेन वा धमति, सः शङ्खध्मा इति भवति, शङ्खध्माः इति भवति। तत्रैव धातोः इति ग्रहणं सूत्रे कुतः कृतम् इत्युक्तम्। आतो नापः इत्येव सूत्रं भवतु इति चेत् तथा न। तत्र धातोः इति इत्यस्य ग्रहणम् अकृत्वा आतो धातोः इत्येव यदि उच्येत तर्हि क्षन्तव्यः, आतो अनापः इत्येव यदि उच्येत तर्हि तत्र हाहान् इत्यादौ तु अनाब्रूपस्य नाम तत्र यत्र आबन्तता वर्तते तत्र तु विद्यमानस्य आकारस्य लोपः न भविष्यति, परन्तु आभिन्नाः ये अन्ये वर्तन्ते तेषामपि लोपः न भविष्यति। विश्वपा अपि च शङ्खध्मा इत्यादिना। किञ्च आभिन्नः यः वर्तते हा हा इति अव्युत्पन्नप्रातिपदिकत्वं यद् भजते तस्य हा हा इत्यत्र विद्यमानस्य आकारस्य लोपः स्यात्। तत्र उक्तमेव यत् नाम आतो नापः, आतः अनापः इत्येव यदि सूत्र्येत तर्हि तावता एव रमा इत्यादि आवन्तेषु लोपव्यावृत्तिः भवति। तत्र लोपस्य व्यावृत्तिः भवतु इत्येव खलु उद्देश्यं। परन्तु तत्र तथा कर्तुं वक्तुं वा न शक्यते। यतोहि तत्र पूर्वसवर्णे दीर्घे तत्र तस्मात् छसो नः पुंस् इत्यनेन नत्वं
यद्यपि भवति हा हान् इति रूपं साध्यते, परन्तु अत्र हा हा इत्यत्र आकारस्य अपि लोपः प्राप्तः भवति यदि धातोः इत्यस्य ग्रहणं न क्रियेत इति वस्तुतः स्वारस्यम् अस्माभिः पठितम्। एवं किल हा हा शस् इत्यवस्था वस्तुतः हा हान् इत्येव रूपम् अपेक्षितं। यदि अत्रापि आकारः लुप्तः तर्हि हा ह अस् हा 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 हास् हा हस् तदेव विश्वपः विश्वपस् इतिवत् हा हस् इति रूपं स्यात्। यदि तु आतोनापः इति सूत्रं कृतं तर्हि हा हा अस् इत्यत्रापि आल्लोपः भवेत् इति उच्यते। यतः अयमपि आभिन्नः एव खलु परन्तु अत्र आलोपः नापेक्षितः। अत्र आलोपः यथा न स्यात् तदर्थमेव सूत्रे धातोः इति ग्रहणं कृतं। धातोः इति ग्रहणसामर्थ्यात् तु अयं तत्र अव्युत्पन्नं नाम अयं शब्दः अव्युत्पन्नप्रातिपदिकत्वेन स्वीक्रियते इति कृत्वा अत्र विद्यमानस्य आ इत्यस्य लोपः अपि न भवति। कुतः अयं धातुभूतः नास्ति। धातोनापः इति यदि उक्तं तर्हि तु लोपः भवति इति भावः। अत्रापि लोपः प्राप्तः स्यात्। लोपस्तु अत्र नापेक्षितः। प्रयोगः सवर्णदीर्घे सति हा हा हान् इत्येव अपेक्षितः वर्तते। धातोः इति ग्रहणे कृते सति तु आबन्तानां लोपादपि वयं रक्षिताः भवामः। विश्वपा शङ्खद्मा इत्यादौ अपि लोपः भवति। कुतः यतः तत्र धातोः आकारः वर्तते। हा हा इत्यत्र तु धातोः आकारः नास्ति इति कृत्वा तत्र तु लोपः कृतेपि धातोः इति पदग्रहणेपि न भवति। परन्तु आतोनापः इति सूत्रे कृते सति तु हा हा इत्यत्रापि आलोपः प्राप्तः भवति इति अस्माभिः पठितम्। तदनन्तरं ङे प्रत्यये तृतीयाविभक्तेः एकवचने उक्तं तत्र मूले टा सवर्णदीर्घः नाम टा प्रत्ययः परतः यदा भवति तदा सवर्णदीर्घः भवति हा हा इति रूपं भवति। चतुर्थीविभक्तेः एकवचने अर्थात् ङे प्रत्यये परतः तु हा है इति रूपं भवति। ङसिङसोस्तु तत्र दीर्घः एव भवति। अतः हा हा ह इत्येव रूपम् उभयत्रापि भवति। ओसि पुनः वृद्धिः भवति हा हौः इति रूपं सिद्धं भवति। ङि प्रत्यये परतः तु गुणे सति हा हे इति रामे इति रूपवत् इति रामे इति रूपवत् रूपम् अत्रापि भवति। तदनन्तरं शेषं विश्वपावत् इत्युक्तं। ततः अस्माभिः कश्चन विशिष्टः विचारः अत्र आरब्धः। कः एषः विशिष्टः विचारः इति चेत् तत्र नाम सूत्रेषु प्रयुज्यते क्त्वः श्नः तत्र क्त्वः इति प्रयोगः समासेन पूर्वोक्तो लिपि इत्यत्र क्त्वः इति प्रयोगः षष्ठ्यन्तः हलश्नशानद्धौ इत्यत्र श्नः इति प्रयोगः षष्ठ्यन्तः सः प्रयोगः तत्र नाम तत्र आकारस्य लोपः दृश्यते षष्ठ्यां परतः अर्थात् पञ्चम्यां च परतः अथवा पञ्चम्यामपि भवितुमर्हति शसि अर्थात् प्रथमाविभक्तेः द्विवचने अपि भवितुम् अर्हति। द्वितीयाविभक्तेः द्विवचने अपि भवितुम् अर्हति। प्रथमाविभक्तेः बहुवचनेन द्वितीयाविभक्तेः बहुवचने भवितुम् अर्हति। अपि च षष्ठी पञ्चमी इत्यनयोः एकवचने अपि श्नः अथवा क्त्वः इत्यादीनि इमानि रूपाणि भवितुम् अर्हन्ति। यतः सर्वेषामपि एतेषां प्रत्ययानां केषां शस् ङस् ङसि इत्येतेषाम् अस् इत्येव अवशिष्यते। अतः समीचीनं। तर्हि तत्र किमित्युच्यते चेत् प्रकृते श्ना अथवा क्त्वा इत्यनयोः यः आकारः सः तु धातोः सकाशात् न लब्धः खलु वर्तते। धातोः सकाशात् यदि सः न लब्धः वर्तते तर्हि कथं वा आतो धातोः इत्यनेन क्त्वा प्रत्ययात् परतः ङसि परतः वा ङस् परतः वा ङसि प्रत्यये परतः वा ङस् प्रत्यये परतः वा कथं वा तत्र अस्माभिः आकारस्य लोपः कर्तुं शक्यते। तर्हि तत्र युक्तिः काचिदाश्रिता।
आतः इति योगविभागात् अधातोः अपि आकारलोपः क्वचित् इत्युक्तम्। योगविभागः क्रियते। योगविभागश्च इष्टसिद्ध्यर्थपरकः भवति इति क्वचित् मूले पूर्वं पठितम्। अग्रे तु पठिष्यते मूले एव ग्रन्थे विशिष्य तत्रापि अव्ययं विभक्तिति सूत्रपठनवेलायां तु मूले एव वक्ष्यति योगविभागस्य इष्टसिद्ध्यर्थकत्वम् अनुमतं वर्तते भाष्ये। अतः तत्र तत्र विशिष्टानां शब्दानां रूपसिद्ध्यर्थं योगविभागाश्रयणम् अस्माभिः क्रियते इति भावः। समीचीनं। ततः तत्र उच्यते आत् इति योगविभागस्तु त्वः श्नः इत्यादौ क्वचित् नाम आम् अस्तु। तत्र व्याख्यायाम् अन्तिमाः पङ्क्तयः इत्थम् आसन्। आतो धातोः इत्यत्र आतः इति विभज्यते आकारान्तस्य भस्य अङ्गस्य लोपः स्यादित्यर्थः। तेन त्वः श्नः इति शसिरूपं सिद्ध्यति। शसि अपि ङसि परतः अपि ङसि प्रत्यये परतः अपि ङस् प्रत्यये परतः अपि एवं चिन्तनीयम्। धातोः योगान्तरम् अर्थात् धातोः इति सूत्रान्तरम् अत्र आरभ्यते। तत्र उच्यते आकारान्तः यः धातुः तदन्तस्य भस्य अङ्गस्य लोपः स्यात् इति द्वितीयस्य सूत्रस्य अर्थः दृष्टः। एवं खलु। तेन विश्वपा इत्यादिषु अपि तत्र आकारस्य लोपः सेत्स्यति इति भावः। कथयति आवन्तव्यावृत्त्यर्थं हाहादिव्यावृत्त्यर्थं चेदम् इति। नाम द्वितीयं सूत्रं कुतः अत्र आरब्धव्यं धातोः तत्र च आतः इत्यस्य अनुवर्तनं कुतः कर्तव्यं नाम व्यावृत्त्यर्थं नाम आवन्तात् अपि तत्र शसि परतः अथवा ङसि अथवा ङसौ अथवा ङसि परतः तत्र आवन्तस्यापि आकारस्य लोपः यथा न स्यात् तदर्थं द्वितीयं सूत्रम् अपेक्षितम्। हाहादिव्यावृत्त्यर्थं हाः इत्यस्मिन् प्रयोगे अपि आ इत्यस्य लोपः यथा न स्यात् तन्निवृत्त्यर्थमपि इदं द्वितीयं सूत्रं यद् रचितं तस्यापि नाम योगविभागानन्तरं धातोः इति यत् द्वितीयं सूत्रं क्रियते तस्य द्वितीयसूत्रस्यापि तत्र प्रयोजनं भवति इति अर्थः। अग्रे कथयति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकम् अजन्तपुल्लिङ्गप्रकरणस्यास्य 57 पाठः आसीत्। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य 58 पाठः अथवा 58तमः पाठः अत्र आरब्धो भवति। तत्र 58 पाठे अस्मिन् वयं तदेव आतो धातोः इत्यत्र व्याख्यायां योगविभागचर्चा या क्रियमाणा वर्तते ततः एव अग्रे पठिष्यामः। आवन्तव्यावृत्त्यर्थं हाहादिव्यावृत्त्यर्थं च इति पङ्क्तेः अग्रे इदानीम् अनुसरामः। तत्र उच्यते आत् इति योगविभागस्तु त्वः श्नः इत्यादौ क्वचिल्लोपार्थः। आत् इति प्रथमः योगविभागः यः कृतः सः श्नः त्वः इति क्वाचित्काः एव ये प्रयोगाः दृश्यमानाः वर्तन्ते शिष्टप्रयोगाः शिष्टैः व्यवहृताः ये वर्तन्ते तेषु यः विद्यते आकारः तस्य आकारस्य लोपः भवतु तदर्थम् अत्र आत् इति योगविभागः क्रियते इति भावः। अतः त्वः श्नः इत्यत्र आकारः धातोः नास्ति चेदपि योगविभागबलात् तेषामपि लोपः सिद्धो भवति इत्युच्यते। अग्रे कश्चन अत्र विचारः उद्ग्रन्थस्थः विचार्यमाणः वर्तते। शब्देन्दुशेखरस्य विचारः अत्र विचार्यमाणः वर्तते। वयम् एतं विचारं यथा सामर्थ्यं यथामति शृणुमः। तत्र कथयति ननु माला इव आचरति माला। एवं खलु। माला इव या आचरति सा अपि माला एव भवति। माला अस्माभिः ज्ञायते। मालावत् या आचरति सा अपि माला भवति।
माला अत्र कस्याश्चित् नाम अपि भवितुम् अर्हति, अथवा माला इति कण्ठे धार्यते, पुष्पेण सुसज्जीकृत्य निर्मितः कश्चन पुष्पसूत्रविशेषः, सापि माला अत्र स्वीकर्तुं शक्यते। समीचीनं। तर्हि माला इव आचरति माला। कथम् अत्र आचरणार्थः कुतः गम्यते, किं विधानं कथयति? आचारकुय्वन्तात् कर्तृकुय्व। एवं खलु। आचारकुय्प् प्रत्ययः क्रियते, तत्करोति तदाचष्टे, अथवा आचारकुय्प् अस्माभिः अग्रे पठिष्यते, तत्करोति तदाचष्टे प्रायः एतेन तु णिच् विधीयते वा इति स्मरामि, परन्तु आचारकुय्प् अपि वर्तते। अतः कृष्ण इव आचरति, कृष्णति, तस्य नामधातुत्वं सम्पद्यते, सनादिः एषः कुय्प् भवति। अतः अग्रे वयं द्रक्ष्यामः, अग्रे पठिष्यामः। तर्हि आचारकुय्वन्तात् नाम सः कुय्प् प्रातिपदिकेभ्यः भवति, नामशब्देभ्यः भवति। अतः माला इति नामशब्दः यः वर्तते, प्रातिपदिकं यद् वर्तते, तस्मात् आचारकुय्प् भवति सनादिः। कुय्वन्तस्य कुय्प् सनादिः इति कृत्वा सनाद्यन्ताधातवः इत्यनेन सनाद्यन्तस्य माला इत्यस्य धातुसंज्ञा भवति। यद्यपि कुय्प् तु तत्र न तिष्ठति, कुय्प् तु सर्वलोपमेव प्राप्नोति, वा न वा? कुय्पः सर्वस्यापि तत्र लोपो भवति, वा न वा? तर्हि माला इति नामधातुः सिद्धः कथयति। कुय्वन्तात् नाम तस्मात् सः नामधातुः यः सनाद्यन्ताधातवः इत्यनेन यस्य धातुसंज्ञा कृता, तस्मात् कुय्वन्तात् धातोः नाम नामधातोः कर्तरि कुय्प्, पुनः कर्तृर्थे कुय्प् विधीयते। अयं कुय्प् कृत्, यः कर्तरि विधीयते। आचारकुय्प् यः विहितः सः सनादिः। तस्य नाम सनादयः केचन प्रत्ययाः वर्तन्ते, तत्र अयमपि एकः भवति। एवं खलु। तत्र सनादिषु एषः आचारकुय्प् अपि भवति। अतः एतदन्तस्य धातुसंज्ञा भवति। यदस्माभिः माला तत्र माला इव आचरति इत्यस्मिन् अर्थे कृतः यः कुय्प्। अधुना यः शब्दः धातुरूपः साधितः माला इति सनाद्यन्ताधातवः इत्यनेन, ततः यः कुय्प् कृतः सः कुय्प् कृत् कुय्प्, अर्थात् कृत् प्रकरणे पठितः कुय्प्, कर्तृर्थे यः विधीयते सोऽपि सः च कुय्प् कृदन्तप्रकरणे पठिष्यते। समीचीनं। कथयति कर्तृकुय्प्। अग्रे कथयति सुबुत्पत्तिः। प्रकृते सुबुत्पत्तिः जायते। समीचीनं। तर्हि अग्रे कथयति अत्र कृतेपि धातुग्रहणे, नाम अस्मिन् प्रयोगे, नाम सुबुत्पत्तिः यदि जाता तर्हि प्रथमाविभक्तेः एकवचने पुल्लिङ्गं यदि, तर्हि तु मालाः इति रूपं भविष्यति। माला इव आचरति यः सः मालाः इति भवेत् इति भाति खलु। यतः विश्वपा इति धातुः वर्तते, तद्वत् अयमपि कश्चन धातुः एव खलु सम्पन्नः। अधुना नामधातुत्वं वर्तते, वा न वा? यतः तत्र आचारकुय्प् यः वर्तते सः सनादिः वर्तते, सनाद्यन्तत्वात् तस्य नामधातुत्वं वर्तते, तदनन्तरं तस्य प्रातिपदिकत्वं सम्पादितं वर्तते। तत्र कथयन्नस्ति सुबुत्पत्तिः, नाम सुबुत्पत्तिः भवति तस्य वचनस्य अथवा तस्याः विभक्तेः वचनस्य विवक्षायां सुबुत्पत्तिः जायते। समीचीनम्। अग्रे उच्यते अत्र कृते धातुग्रहणे, एवं किल, नाम सूत्रे, नाम माला इत्यत्र कथयन्नस्ति, तत्र आदौ धातोः इत्यस्य सूत्रस्य सङ्गतिः उच्यमाना वर्तते। अत्र कृतेपि धातुग्रहणे, नाम सूत्रे यदि धातुग्रहणं क्रियते धातोः इति यदि उच्यते, तर्हि अपि
कथयति शसादौ आल्लोपः दुर्वारः। धातुग्रहणः तत्र धातुग्रहणं कृतं चेदपि शसादौ परतः आल्लोपः नाम आकारस्य यः लोपः वर्तते सः आकारलोपः दुर्वारः नाम वारयितुं न शक्यते इति। वा न वा? कथयति स्नाद्यन्ताधातवः इति धातुत्वात्। सत्यं, क्विपः स्नाद्यन्ताधातवः इत्यनेन धातुसंज्ञा उक्ता। आदन्तत्वाच्च आदन्तत्वमपि वर्तते। वा न वा? परन्तु धातुग्रहणं यदा क्रियते नाम कृते धातुग्रहणे शसादौ आल्लोपः दुर्वारः नाम शसादौ आल्लोपः वारयितुं न शक्यते। कथं वारणं भवितुम् अर्हति? तत्र उच्यते खलु आकारान्तः यः धातुः तदन्तस्य भस्य अङ्गस्य लोपः स्यात्। तर्हि सा सर्वापि स्थितिः अस्यापि वर्तते एव खलु। माला इति स्नाद्यन्ताधातवः इत्यनेन सूत्रेण माला इत्यस्य धातुसंज्ञा वर्तते। अतः धातोः अयम् आकारः भवति। अतः आलोपः यः वर्तते सः वारयितुं न शक्यते। मूलतः माला इति शब्दः प्रातिपदिकरूपः आसीत्, परन्तु तदनन्तरं तत्र तस्य धातुत्वम् आगतं चेत् तत्र आतो धातोः इत्यनेन तस्य आकारस्य लोपः भविष्यत्येव। तस्य आदन्तत्वमपि अस्ति, एवं खलु। तर्हि अग्रे कथयति न च अनापः इति वक्तव्यम्, एवं खलु। इति वार्तिक आबन्तेषु नाल्लोपः इति शङ्क्यम्, एवं खलु। अनापः इति वक्तव्यम् इति वार्तिक आबन्तेषु, इति वार्तिकात् आबन्तेषु इत्यस्ति विग्रहः। इति वार्तिकात् नाम अनापः इति वक्तव्यं। नाम आबन्ताः ये सन्ति शब्दाः तेभ्यः सोर्लोपः न भवति, एवं खलु। आबन्तेषु नाल्लोपः इति शङ्क्यं। नाम अत्र शसादौ विभक्तौ परतः मालाशब्दात् शस् इत्यादि विभक्तिः यदा परतः भवति तदा आल्लोपः न भवति इति न शङ्कनीयम्। कुतः? कथयति उक्तरीत्या योगविभागम् अभ्युपगम्य, यथा अस्माभिः त्वः श्नः इत्यादीनां रूपाणां सिद्ध्यर्थं योगविभागः आश्रितः, तादृश उक्तरीत्या योगविभागम् अभ्युपगम्य नाम योगविभागम् अत्र वयं स्वीकृत्य अवगत्य अनापः इति वार्तिकस्य प्रत्याख्यातत्वात्। नाम अनापः इति भाष्यवार्तिकं प्रत्याख्यातं वर्तते, एवं खलु। अतः तेन वार्तिकेन आबन्तेषु अत्र आल्लोपः न इति न शङ्क्यम् इति यद्भवद्भिः उच्यते तद् इति चेत् नैवम्, एवं रीत्या न चिन्तनीयम्। कुतः? कथयति एतद्वार्तिकभाष्यप्रामाण्यादेव, नाम इदं यद्वार्तिकं वर्तते अनाप इति वाच्यं, तस्य वार्तिकस्य भाष्यप्रामाण्यं नाम तस्य तद्वार्तिकगतं यद् भाष्यं वर्तते तस्य प्रामाण्यादेव आबन्तेभ्यः आचारक्विवभावबोधनात् किं कथयति भाष्यप्रामाण्यादेव आबन्तेभ्यः आचारक्विप अभावबोधनात्। नाम आबन्तेभ्यः आचारक्विपः प्रवृत्तिरेव न भवति, आबन्तेभ्यः आचारक्विप् न सम्भवति इति। इति शब्देन्दुशेखरे प्रपञ्चितं। नाम एतद् भाष्यप्रामाण्यादेव आबन्तेभ्यः नाम आबन्ताः ये सन्ति शब्दाः तेभ्यः आचारक्विप् न भवति। तर्हि आचारक्विपेव न भवति, तर्हि उपरि यापि कल्पना कृता सा सर्वापि व्यर्था खलु। माला इव आचरति माला, न वा? पुनः ततः कर्तरि क्विप् एतादृशं सर्वं न भवत्येव।
तत्र भाष्यसिद्धान्तितं वर्तते आबन्तेभ्यः शब्देभ्यः आचारकुबेव न भवति। तर्हि आचारकुबेव न भवति तर्हि एषः सर्वोपक्षः त्रयः विचार्यमाणः वर्तते। अपि च इदं भाष्यम् इदं वार्तिकमेव भाष्ये प्रत्याख्यातं वर्तते। अतः आबन्तात् माला इत्यस्मात् शब्दात् प्रकृते आल्लोपः भवितुं नाम अस्य शब्दस्य प्रकृते अनापिति वक्तमिति वार्तिकसामर्थ्यात् आल्लोपः एव न भवितुम् अर्हति इति कृत्वा तत्र नाम माला इत्यस्मात् यद्यपि कुप् कृतः तस्य धातुत्वं निर्मितं तस्य तदनन्तरं कर्तरि कुप् पुनः विहितः ततः तस्य मूलतः आबन्धत्वं तु नापयाति खलु। अतः एतस्य पक्षस्य उद्भावं कृत्वा भाष्ये उक्तस्य वार्तिकस्य प्रत्याख्यानं च पुरस्कृत्य माला इत्यादिषु शब्देषु आचारकुवादिकं विधाय ततः परं तत्र शसादुविभक्तिषु परतः आल्लोपः न भवति इति प्रतिपादनं मालाः इत्येव तत्र द्वितीयाविभक्तेः बहुवचनादौ अपि रूपं भवति। आचारकुबन्तत्वात् तत्र लोपः न भवति इति यद् प्रतिपाद्यमानं वर्तते तद् असाधुः, तद् भाष्यविरुद्धं वर्तते। कुतः? यतः तत्र नागेशभट्टेन तत्र किं प्रतिपादितं वर्तते नाम एतद् वार्तिकभाष्यप्रामाण्यादेव नाम अनापिति वक्तव्यम् इत्यत्र वार्तिकस्य यद् भाष्यं वर्तते तस्य प्रामाण्यं तद् भाष्यं पुरस्कृत्य अत्र तद् प्रमाणभूतं तद् भाष्यमत्र प्रमाणभूतं भवति। अतः तत् प्रामाण्यं पुरस्कृत्य एव तत्र प्रतिपाद्यते यत् आबन्तेभ्यः कुविभावः भवति। आबन्तेभ्यः आचारकुविप् न सम्भवति न भवति इति तत्र प्रतिपाद्यते इति भावः। एवं खलु। तर्हि नाम एषा कल्पना एव अत्र न युज्यते इति नाम अत्र एतावतः अस्य अभिप्रायः कः? यद्यपि सद्यः मूले एते विचाराः न चर्चिताः वर्तन्ते, उद्ग्रन्थस्थः विषयः अनुसन्धानात्मकः विषयः च अयं भवति। एवं खलु। अत्र तु एतावदेव विचारितं वर्तते यत् तत्र माला इत्यस्मात् शब्दात् आचारकुवं प्रतिपाद्य ततः कर्तृकुवं कृत्वा ततः शसादौ विभक्तिषु परतः तत्र आल्लोपः न स्यात् अनापिति वक्तमित्यनेन वार्तिकेन। अतः तादृशानि तत्र रूपाणि तत्र न तत्र तद् वार्तिकमादाय आल्लोपः न स्यात्, परन्तु तस्य वार्तिकस्य तु प्रत्याख्यानमेव कृतं वर्तते। अतः आल्लोपः अत्र भवेदेव इत्यादिकं यद् भवन्तः वदन्तः सन्ति तत्र द्वितीया बहुवचने च मालः इत्यादीनि रूपाणि विश्वपा इति शब्दवत् प्रतिपादयन्तः सन्ति। तत् वस्तुतः सा कल्पना एव वस्तुतः असत्, अथवा सा कल्पना एव प्रकृते भवतां न युज्यते इति अत्र उक्तं वर्तते इति भावः। विशेषस्तु एतस्य विचारस्य ज्ञानाय अस्माभिः शब्देन्दुशेखरग्रन्थः द्रष्टव्यः भवति। तत्र एते विषयाः स्पष्टताम् इतोपि गच्छन्ति भवतु। व्याख्यात्रा उक्तम्, अतः यथामति तस्य अत्र अथवा यथाशक्ति तस्य समन्वयनाय अस्माभिरपि यत्नः कृतः। अग्रे भवन्तः पश्यन्ति चेत् अग्रे उच्यते इत्यादन्तप्रकरणम् इत्येवं च इदम् आदन्तप्रकरणम् आकारान्तपुल्लिङ्गशब्दानां व्यवस्था अत्र एतावता परिसम्पन्ना भवति इति भावः। एवञ्च सर्वेपि आकारान्तपुल्लिङ्गशब्दाः यावन्तः अपि एतावता सन्ति जगति तेषां सर्वेषामपि व्यवस्था अत्रैव वर्तते। ते एवमेव विश्वपा इति शब्दवत् रूपाणि अर्हन्ति। अव्युत्पन्नं परातिपदिकं यदि किमपि आकारान्तं वर्तते तद् हा इति शब्दवत् प्रवर्तते। विशिष्टाश्च प्रयोगाः क्वचित् प्रयुक्ताः वर्तन्ते तत्र प्रत्ययनिर्देशाय वा, यथा त्वः श्नः इत्यादि प्रत्ययविकरणानां निर्देशाय विशिष्टाः प्रयोगाः च यदि क्वापि स्वीकृताः वर्तन्ते तेषामपि अत्र रूपसिद्धिः अस्माभिः एतत्
आकारान्तपुल्लिङ्गप्रकरणं पुरस्कृत्य कर्तुं शक्यते। इतः बहिः आकारान्तपुल्लिङ्गशब्दानां विषये नास्ति अन्यः विशेषः। भवतु। जानीमः वयं यत् प्रत्याहारवर्णक्रममाश्रित्य एव सर्वान् शब्दान् पठन्तः स्मः। अतः तत्र इदानीम् अग्रिमः क्रमः भवति। तत्र इकारान्तानां शब्दानाम्। अतः कथयति अथ इकारान्ताः निरूप्यन्ते। अत्र कदाचित् एतादृशी अपि जिज्ञासा भवतां जायेत यत् तत्र इकारान्ताः नैव ह्रस्व अकारान्तपुल्लिङ्गाः पठिताः, तदनन्तरम् आकारान्तपुल्लिङ्गाः पठिताः शब्दाः। अधुना तावत् प्लुत अकारान्तपुल्लिङ्गाः शब्दाः अपि कुतः न पठ्यन्ते इति चेत् तथा न सम्भवति। प्लुतविधानं तु प्रायशः आधिक्येन सम्बोधनादौ एव प्रवर्तते इति। तत्र च व्यवस्थायां महान् भेदः नास्ति। सम्बोधने तु तदेव प्लुतः अस्ति चेदपि ततः परतः विद्यमानस्यापि सोर्लोपः भवति। अतः हे राम इत्यादीनि एव रूपाणि तत्रापि भवन्ति, अतः अस्माभिः पूर्वं पठितानि। अतः प्लुते तत्र यः कोऽपि विशेषः अथवा प्रयोगबाहुल्यम् अथवा सर्वत्रापि प्लुतः भवति अथवा प्लुतयुक्तानामपि सर्वाणि अपि रूपाणि सम्भवन्ति इति नास्ति इति कृत्वा तद्विषये अत्र चर्चा अनपेक्षितत्वान् न क्रियते। अधुना अग्रे कथयति अथ इकारान्ताः निरूप्यन्ते। नाम इकारान्ताः नाम पुल्लिङ्गेष्वपि इकारान्ताः शब्दाः ये सन्ति तेषां निरूपणम् अधुना क्रियते इति। तत्र कथयति हरिरिति मूले पश्यन्तु। हरिरिति मूले सत्यं द्रष्टुं शक्यते। मूलेपि उक्तम् इत्यादन्ताः, तदनन्तरं प्रयोगः आरब्धः हरिः इति। हरि इति शब्दः भवति। तत्र इकारान्तः एषः शब्दः भवति। अव्युत्पत्तिपक्षे साक्षात् हरिशब्दः एव स्वीक्रियते। व्युत्पत्तिपक्षे अपि अत्र प्रकृतिप्रत्ययविभागकल्पना कर्तुं शक्यते। कोशेषु च अस्माभिः द्रष्टुं शक्यते। हरणेति धातोः औणादिकप्रत्ययः अत्र कश्चन इ इत्यादि प्रत्ययः यदि क्रियेत ततः अत्र धातोः च ऋवर्णस्य स्थाने गुणादिकं च विधाय हरिः इति अस्य प्रयोगस्य रूपसिद्धिः अस्माभिः कर्तुं शक्यते। समीचीनम् इति तत्र कश्चन अस्ति विशेषः। भवतु। अत्र तु प्रथमाविभक्तेः एकवचने यः कोऽपि विशेषः तथा महान् नास्ति, अर्थात् पठितः एव अस्ति। योऽपि विशेषः अत्र वर्तते सः अस्माभिः पठितः वर्तते। हरिशब्दात् सुप्रत्ययः, ततः तस्य रुत्वम् अर्थात् स सजुषोरुः इत्यनेन रुत्वं तस्य रेफः अवशिष्यते। खरवसानेव विसर्जनीयः इत्यनेन सूत्रेण तस्य स्थाने विसर्गः आगच्छति। हरिः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति तदेव कथयन्नस्ति। हरिशब्दात् सुः ऋत्वविसर्गौ एवं खलु हरिः इति रूपं सिद्ध्यति। अग्रे कथयति विशिष्टः अस्ति अत्रापि विचारः। मूले नास्ति परन्तु व्याख्यात्र उच्यमानः अस्ति। प्रथमाविभक्तेः एकवचने एव विशेषः कश्चन उच्यमानः वर्तते। कः तत् पश्यन्तु। न च विसर्जनीयस्य अकारादुपरि उपसङ्ख्यानेन एवं खलु विसर्जनीयः अयोगवाहः भवति। एवं खलु वाहयन्तीति वाहः न विद्यते योगः येषां वर्णसमाम्नायेषु ते अयोगवाहः इति व्युत्पत्तिः पूर्वं पठिता खलु। तादृशः एव अयोगवाहः। ये च अयोगवाहः अस्माभिः पूर्वं पञ्चशाः परिगणिताः, तेषु एव अयोगवाहेषु अयमपि तत्र अयोगवाहः अन्यतमः भवति। तस्य च अकारस्य उपरि पाठः अनुमतः वर्तते इति अस्माभिः पूर्वं विस्तरेण पठितम्।
अपि च न केवलं तत्र अकारस्य उपरि एव अस्य पाठः अनुमतः वर्तते, परन्तु शर्षु अपि शरप्रत्याहारस्थवर्णेष्वपि अस्य पाठः अनुमतः वर्तते इति भावः। कथयति न च विसर्जनीयस्य अकारात् उपरि, नाम अकारस्य सविधे तत्रैव उपसङ्ख्यातत्वेन अच्त्वात्, नाम उपसङ्ख्यात् नाम तत्र तस्य गणना कृता अस्ति इति कृत्वा तस्य अच्त्वं भवति। नाम स्वरः एषः विसर्गः। कथयति तस्मिन् परतः, नाम तादृशस्वररूपे विसर्गे परतः रेफात् इकारस्य, एवं खलु, अर्थात् हरि इत्यत्र रेफः यः वर्तते तस्मात् परतः विद्यमानः यः इकारः, तस्य इकारस्य यणादेशसङ्ख्यः, एवं खलु, केन इको यणचि भवितुमर्हति खलु तथा। विसर्गः स्वरः वा न वा, ततः पूर्वम् इकारः अस्ति इक्, अतः इकः स्थाने यण् स्यात् अचिपरतः। तर्हि अचिपरतः तस्य स्थाने यण् यदि जातः तर्हि किं रूपम्? तर्हि तत्र अनिष्टं रूपं भविष्यति। हर्य् विसर्गः एवं रीत्या अनिष्टप्रयोगः भविष्यति, हरिः इति न भविष्यति। परन्तु तथा शङ्का न कर्तव्या इत्युच्यते। कुतः? अग्रे कथयति यणादेशे कर्तव्ये विसर्जनीयस्य असिद्धत्वात्। यणादेशः केन क्रियते? इको यणचि। सा का अथवा इको यणचि इति कस्याम् अन्तर्भवति इति चेत् सपादसप्ताध्याय्याम् अन्तर्भवति वा न वा। सपादसप्ताध्यायी नाम षष्ठाध्याये इको यणचि भवति, अतः तत् पूर्वमस्माभिः पठितमेव। अतः सपादसप्ताध्यायी एषा, अतः तेन यणि कर्तव्ये विसर्जनीयस्य असिद्धत्वं भवति। खरवसानयोर्विसर्जनीयः इति तु सूत्रं त्रिपादी भवति। अतः त्रिवाद्यां सत्वात् तत्र यणविधायकस्य शास्त्रस्य इको यणचि इत्यस्य दृष्टौ विसर्गः एव नास्ति, तस्य दृष्टौ तत्र परतः रेफः एव अस्ति, एवं खलु। वस्तुतः ससजुषो रुः इत्यनेन रुत्वं खलु क्रियते स इत्यस्य, वस्तुतः सः अपि नास्ति इको यणचि इत्यस्य दृष्टौ, यतः ससजुषो रुः इत्यपि त्रिपादी एव किल। आम्, सुप्रत्ययः यः विहितः स्वौजस्मौढ्छष्टाभ्यां सः तु अस्ति, परन्तु तस्मिन् परतः यण् न भवति, तस्मिन् परतः यणः प्रवृत्तिः न भवति इति कृत्वा हरिः इत्यत्र इकारः यः वर्तते तस्य तत्र यण् इति न भवति, यतः यण् विधायकं यत् शास्त्रं वर्तते तद्दृष्टौ परतः तत्र विसर्गः एव नास्ति। सः परतः तत् शास्त्रं यणविधायकं शास्त्रम् इको यणचि परतः विसर्गमेव न पश्यति इति भावः, एवं खलु। ततः तत्र अग्रिमः विचारः अत्र कर्तव्यः वर्तते। एकवचने यावन्तः विचाराः सम्भूताः ते कृताः, यावद्विचारसम्भवः आसीत् सः कृतः। इदानीम् अग्रे उच्यते प्रथमयोः पूर्वसवर्ण इति। मूले पश्यन्तु, प्रथमयोः पूर्वसवर्णः हरि इत्युच्यते, एवं खलु। तत्र कथयन्नस्ति हरि औ इति स्थिते अनेन पूर्वसवर्णदीर्घे सति हरि इति रूपम् इत्यर्थः, एवं खलु। अन्यथा हरि औ इत्यत्र यण् खलु भवति प्राप्तः इको यणचि इत्यनेन। यण् तु यदि स्यात् तर्हि हर्यौ इति अनिष्टं रूपं स्यात्। अतः प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वपरयोः स्थाने पूर्वसवर्णदीर्घ एकादेशः क्रियते। वयम् अत्र पश्यन्तः स्मः यत् पूर्वः अस्ति इकारः, परतः वर्तते औकारः। अतः अनयोः द्वयोः अपि इकार औकारयोः स्थाने तत्र पूर्वः यः वर्तते इकारः तस्य सवर्णी दीर्घः भवति। अतः
हरी इति रूपं भवति इत्यर्थः इति पङ्क्तेः अभिप्रायः। मूले च उक्तं प्रथमेव पूर्वसवर्णः हरी इत्यस्य च अयम् अभिप्रायः। अग्रे कथयति ज्यसि नाम जस् प्रत्ययः यदा परतः भवति तदा हरि अस् इति स्थिते एवं किल पूर्वसवर्णदीर्घे प्राप्ते पूर्वसवर्णदीर्घः यदि स्यात् चिन्तयन्तु यद्यपि सः न भवति यतः तस्य उपायान्तरमत्र उच्यते तस्य अपवादः कश्चन अन्यः अत्र उच्यते यदि प्रकृते जसि परतः पूर्वसवर्णदीर्घः स्यात् तर्हि हरि अस् हरीस् सस्य ऋत्वविसर्गे सति हरीः इति प्रथमाविभक्तेः बहुवचने रूपं भवति स्म। परन्तु सः तु अनिष्टः प्रयोगः अपेक्षितः हरयः इति। अतः तत्र उच्यते यत् हरिजस् इति स्थिते सवर्णदीर्घे प्राप्ते अग्रे उच्यते ज्यसि च नाम सूत्रारम्भः क्रियते जसि च इति। जसि इत्यत्र तत्र सप्तमी विभक्तिः भवति एकवचनं च भवति अर्थात् सप्तमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। च इति अव्ययपदं भवति। सम्यक् व्याख्याता कथयति ह्रस्वस्य गुणः इत्यनुवर्तते। तत् समग्रमपि सूत्रमत्र अनुवर्तते। वयं पश्यन्तः स्मः सप्तमाध्यायस्य तृतीयपादस्य नवोत्तरशततमं सूत्रम् इदं भवति। सम्यक् गुणः इत्यनुवर्तते। तदनन्तरं तत्र कथयति अङ्गस्य इत्यधिकृतं ह्रस्वेन विशेष्यते नाम अङ्गस्य इत्यस्यापि अत्र अधिकारः वर्तते। अङ्गाधिकारे इदं सूत्रं पठ्यते इति। अङ्गाधिकारश्च अष्टाध्याय्यां कुतः क्व यावत् इति अस्माभिः पूर्वं पठितमेव। अङ्गस्य इति अधिकृतं ह्रस्वेन विशेष्यते। अग्रे उच्यते तदन्तविधिः नाम तदन्तविधिः भवति तदाह ह्रस्वान्तेत्यादिना मूले पश्यन्तु सूत्रार्थं पश्यन्तु ह्रस्वान्तस्य अङ्गस्य नाम तादृशम् अङ्गं यस्य अन्ते ह्रस्वः कश्चन वर्णः भवति ह्रस्वान्तस्य अङ्गस्य गुणः स्यात् नाम गुणः भवति। गुणवर्णाः के भवन्ति इति वयं जानीमः। गुणः स्यात् जसि परे नाम जस् इति प्रत्ययः परतः भवति यदा तदा। समीचीनम्। तर्हि तत्र मूले उक्तं हरयः इति। तर्हि का स्थितिः हरि अस् इत्यवस्थायां कथयति व्याख्याता अलोन्त्यपरिभाषया अन्त्यस्य गुणः इति नाम अलोन्त्यस्य च इति परिभाषाद्वारा हरि इत्यत्र यः अन्तिमः स्वरः वर्तते इकारः तस्य स्थाने गुणः भवति इति। एवं खलु तत्र कथयति इकारस्य तालुस्थानसाम्यात् एवं खलु इकार इचुविषाणां तालु इति खलु गुणवर्णेषु अपि तालुस्थानम् एकारस्य भवति। एदैतोः कण्ठतालु एवं खलु कथयति तालुस्थानसाम्यात् एकारः एव तत्र भवति। हरे अस् इति स्थितिः जायते। अग्रे कथयति अयादेशः नाम हरे इत्यत्र यः एकारः तस्य स्थाने ऐ इति आदेशो भवति। हरै अस् हरयस् ततः ऋत्वविसर्गौ इति भावः नाम हरयस् इत्यत्र तत्र सकारः यः वर्तते तस्य स्थाने ऋत्वं भवति तस्य च विसर्गः इति आदेशः भवति। एवं खलु अतः तत्र हरय अस् हरयस् सुप्रत्ययः सस्य ऋत्वविसर्गे सति हरयः इति रूपं तत्र सिद्धं भवति इति भावः। समीचीनम्। इति प्रथमा विभक्तिः अस्माभिः इकारान्तपुल्लिङ्गशब्दस्य एषा अत्र साधिता। समीचीनम्। इदानीं सम्बोधनप्रथमायाः क्रमः भवति। तत्र व्याख्याता उपस्थापयति पश्यन्तु हे हरि
हे इति सम्बोधनवाचकम् अव्ययम् अथवा हरि इति शब्दस्यापि सम्बोधनत्वस्फोरणाय प्रयुक्तम् एकम् अव्ययं भवति। एवं खलु। तर्हि तत्र किमुक्तं चेत् हे हरि स इति स्थिते नाम इत्यस्याम् अवस्थायाम् अग्रे कथयति ह्रस्वस्य गुणः इति सूत्रम्। इदं सूत्रं तु जसि च इति सूत्रात् प्राक्तनं सूत्रं भवति, परन्तु प्रक्रियानुरोधेन अधुना अस्य सूत्रस्य अत्र ग्रहणं कृतम् अथवा पठनं कृतं। तत्र ह्रस्वस्य इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। गुणः इति तु प्रथमान्तं भवति। तत्र कथयति व्याख्याता सम्बुद्धौ च इत्यतः सम्बुद्धौ इत्यनुवर्तते। समीचीनम्। अङ्गाधिकारे इदमपि सूत्रं भवति, अर्थात् अङ्गस्य इत्यपि अनुवर्तते। कथयति तदाह सूत्रार्थम् आह सूत्रार्थं कथयति इति भावः। किं कथयति पश्यन्तु। तत्र मूले ह्रस्वस्य गुणः स्यात् सम्बुद्धौ, नाम ह्रस्वः यः वर्तते तस्य गुणः भवति कदा? यदा सम्बुद्धिः परतः भवति। सम्बुद्धिः च नाम का इत्यपि वयं जानीमः। एकवचनं सम्बुद्धिः इति। सम्बोधने सुप्रत्ययस्य सम्बुद्धिः इति नाम भवति इति अपि अस्माभिः पठितं। समीचीनम्। तर्हि ह्रस्वस्य गुणः स्यात् सम्बुद्धौ। अस्माकं सविधे हरिशब्दात् परतः सम्बुद्धिः वर्तते एव, सुप्रत्ययः इत्यर्थः सम्बोधने। अतः कथयति व्याख्याता अग्रे अनेन रेफात् इकारस्य गुणः एकारः, नाम रेफात् परतः यः इकारः वर्तते तस्य इकारस्य स्थाने गुणवर्णः एकारः भवति इत्यर्थः। अतः तत्र हरे सु इति स्थितिः जायते। तदनन्तरं कथयन्नस्ति सम्बुद्धिलोप इति। मूले पश्यन्तु एङ् ह्रस्वात् इति सम्बुद्धिलोपः। एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रं हे राम इति रूपसाधनवेलायाम् अस्माभिः यत् पठितं तदेव सूत्रम् अत्रापि प्रवर्तते। तेन सूत्रेण सम्बुद्धेः लोपः अत्र भवति। हे हरे, हे हरे इति रूपं तत्र सिद्धं भवति। अग्रे कथयति कञ्चन विशेषं व्याख्याता। न तु अत्र ह्रस्वात् परत्वम् अस्ति। एवं खलु। नाम हरि एतस्मात् सुप्रत्ययः विधीयते। सः ह्रस्वः अस्ति। ह्रस्वात् नाम हरिति शब्दस्य ह्रस्वत्वम् आदाय एव सु इति या सम्बुद्धिः तस्याः लोपः खलु कर्तुं शक्यते। अतः तथा अत्र न चिन्तनीयं। नाम अत्र ह्रस्वात् परत्वं सम्बुद्धेः नास्ति। कुतः कथयति परत्वान्नित्यत्वाच्च सम्बुद्धिगुणे कृते ह्रस्वात् परत्वाभावात् इति। ह्रस्वस्य गुणः अत्र परत्वं भजते। कस्मात्? तत्र सम्बुद्धिलोपापेक्षया एङ् ह्रस्वात् सम्बुद्धेः। अतः परत्वं वर्तते, नाम अष्टाध्याय्यां परत्वं वर्तते। कस्य? ह्रस्वस्य गुणः इत्यस्य। अतः ह्रस्वस्य गुणः अत्र परत्वमपि भजते, नित्यत्वमपि भजते। एवं खलु। यदि सोर्लोपः कृतश्चेदपि ह्रस्वस्य गुणः इत्यनेन प्रकृते गुणः भवितुमर्हति वा न वा?
लोपः कृतश्चेदपि प्रत्ययलक्षणत्वं समाश्रित्य गुणः भवेत् खलु। लोपः केन क्रियते? लोपः तत्र एकवचनं सम्बुद्धिः इत्यनेन खलु क्रियते। अतः प्रत्ययलक्षणं समाश्रित्य पुनरपि प्रकृते यः तत्र गुणः वर्तते सः प्रवर्तते एव। अतः सः नित्योऽपि वर्तते। कृताकृतप्रसङ्गीयो विधिः सः नित्यः इति खलु वदामः। अतः कृताकृतप्रसङ्गित्वात् अस्य गुणविधायकशास्त्रस्य नित्यत्वात् परत्वात् च आदौ एव प्रवृत्तिः भवति। लोपात् प्रागेव प्रवृत्तिः भवति। लोपात् प्राक् प्रवृत्तिः यदि भवति तर्हि हरि इति शब्दे इकारः नावशिष्यते ह्रस्वः, तस्य गुणः भवति। हरे इति दीर्घः भवति। अतः एङः परत्वादेव, नाम एङह्रस्वः सम्बुद्धे इत्यत्र एङः परत्वादेव अत्र सम्बुद्धेः लोपः अस्ति इति भावः। समीचीनम्। इति सम्बुद्धौ हे हरे इति रूपं सिद्धं। द्विवचने हे हरी इत्यत्र तत्र यथा प्रथमाविभक्तेः एकवचने पूर्वसवर्णदीर्घद्वारा हरी इति रूपं साधितं तद्वत् प्रकृते अपि हरी इति रूपं सिद्धं भवति इत्यर्थः। ततश्च बहुवचने प्रथमाविभक्तेः बहुवचने यथा हरयः तद्वदेव सम्बोधनबहुवचने अपि हे हरयः इति रूपं भवति। नास्ति तत्र विशेषः। विशेषस्तु एकवचने एव, स च अस्माभिः पठितः। समीचीनम्। अग्रे कथयति व्याख्याता। हरिमिति मूले पश्यन्तु। द्वितीयाविभक्तेः एकवचनस्य रूपं दत्तम् अस्ति। हरिं तत्र स्मारयन् अस्ति। रामम् इत्यत्र पठितं शास्त्रं स्मारयन् अस्ति। कथयति अमिपूर्वे रूपं, नाम हरि अम् इत्यवस्थायाम् अमिपूर्वः इत्यनेन अकोम्यचि परतः पूर्वपरयोः स्थाने पररूपमेकादेशः भवति इति तत्र उक्तम्। अतः तत्र पूर्वपरयोः स्थाने, नाम पूर्वः अत्र इकारः भवति, परतः अत्र अम् इत्यस्य अकारः भवति। अतः अनयोः द्वयोः अपि स्थाने तत्र इ इत्येव एकादेशः भवति। अतः हरिम् इति रूपम् अत्र सिद्धं भवति। द्विवचने नास्ति विशेषः। औट् इति प्रत्ययः भवति, औ इति अवशिष्यते। प्रथमयोः पूर्वसवर्णः इत्यनेन यथा प्रथमाविभक्तेः द्विवचने सम्बोधनद्विवचने च हरि इति रूपं साधितं, तद्वत् द्वितीयाविभक्तेः द्विवचने अपि हरि इत्येव रूपं तत्र भवति इति भावः। बहुवचने प्रयोगं लिखति तत्र मूले हरीन्। व्याख्याता तत्र कथयति हरीन् इति, अर्थात् मूले हरीन् इति बहुवचनस्य द्वितीया बहुवचनस्य प्रयोगः प्रदत्तः वर्तते इत्यर्थः। सम्यक्। कथयति हरीन् इति अग्रे पश्यन्तु। पूर्वसवर्णदीर्घे तस्मात् छसः इति न त्वम्, एवं खलु। हरिशब्दात् जस्, तस्य अस् अवशिष्यते। हरि अस्, प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः भवति। हरीस् इत्यवस्थायां तदेव तस्मात् छसो नः पुंसि इत्यनेन सूत्रेण नकारस्य स्थाने सकारस्य स्थाने नकारः विधीयते। अतः हरीन् इति रूपं द्वितीयाविभक्तेः बहुवचने भवति। प्रकृते यः अन्त्यः वर्तते नकारः, तस्य नकारस्य अट्कुपाङ्गं व्यवायेपि इत्यनेन तु णत्वं न भवति। कुतः? पदान्तस्य इत्यनेन पदान्ते विद्यमानस्य नकारस्य णत्वस्य निषेधस्य उक्तत्वात्, यथा रामान् इत्यत्र अस्माभिः विस्तरेण पठितमेव।
समीचीनम् इति द्वितीया विभक्तिः अपि अस्माभिः अत्र पठिता भवति। अधुना तावत् तृतीया विभक्तिविषये अत्र अग्रे अस्माभिः पठ्यते। अत्र केचन विशेषाः सन्ति, बहुविधाः विशेषाः अत्र अस्माभिः ज्ञेयाः वर्तन्ते। तान् मनसि कृत्य एव वयम् इदानीम् अग्रे पठामः। आम्, तर्हि तत्र कथयति, व्याख्याता एव कथयन्नस्ति। तृतीया एकवचने हरि आ इति स्थिते घिकार्यं वक्ष्यन्, घिकार्यं वर्तते अग्रे आङ्गोनास्त्रियाम् इति अग्रे पठिष्यते। तेन टा स्थाने न इति उच्यते। तद् टा स्थाने न इति आदेशः एव वस्तुतः घिकार्यं नाम घिसंज्ञां निमित्तीकृत्य प्रवर्तते इति भावः। समीचीनं। कथयति तृतीया एकवचने हरि आ इति स्थिते घिकार्यं वक्ष्यन् नाम घिकार्यम् अग्रे वदिष्यति। घिसंज्ञाम् आह नाम घिसंज्ञां कथयति। तर्हि घिसंज्ञा विधायकं सूत्रं तत्र वर्तते अग्रे शेषोऽघ्यसखि इति वर्तते। तत्र शेषः इति एकं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। द्वितीयं पदं भवति घि इति। तद् द्वितीयं पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचने भवति, नपुंसकलिङ्गे स्वीकर्तुं शक्यते। तृतीयं पदं भवति असखि इति। तत्र असखि इत्यपि प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनं। तत्र सखि इति शब्दस्य स्वस्य रूपमेव गृहीतं भवति। सम्यक्। अतः न सखि असखि इति तत्र विग्रहः अपि उच्यते। अतः शब्दस्वरूपम् इत्यस्य तद् शब्दस्वरूपमिति मनसि कृत्य तत्र सखि इति शब्दः लिखितः वर्तते। तस्य नपुंसकत्वेन एव निषेधः कृतः वर्तते। प्रथमान्तम् इदं पदमिति अस्माभिः अत्र बुद्धौ स्थापनीयम्। सम्यक्। अत्र किं किम् अनुवर्तते तत् कथयन्नस्ति अग्रे व्याख्याता। कथयति यूस्त्र्याख्यौ नदी इत्यतः यू इत्यनुवर्तते। तस्मात् सूत्रात् यू इत्यस्य अनुवृत्तिः भवति इति। कथयति इश्च उश्च यू। यू तत्र नाम यः ततः यू इत्यनुवर्तते तस्य विग्रहः अस्ति उच्यमानः। इश्च उश्च यू। अग्रे कथयति इवर्णश्च उवर्णश्च इति अर्थः। नाम एवं रीत्या अस्य अर्थः अवगन्तव्यः। अत्र इ इत्यनेन ह्रस्वः इकारः, तत्र इश्च उश्च इत्यनेन इ अपि च उ इति वर्णद्वयं विवक्षितं वर्तते इति। तत्र पश्यन्तु, यणसन्धिं यदि कुर्मः तर्हि इतरेतरयोगद्वन्द्वसमासे सति नाम इ उ अनयोः इतरेतरयोगद्वन्द्वसमासः यदि क्रियते तर्हि इ स्थाने य भवति, य उ। एवं खलु। तत्र इतरेतरयोगद्वन्द्वः यदि स्वीकृतः तर्हि प्रथमाविभक्तेः द्विवचनम् अत्र भवति। ततः गुरु इतिवत् यू इति अत्र रूपं भवति इति भावः। सम्यक्। इवर्णश्च उवर्णश्च इत्युक्तं। सम्यक्। अन्यत् किं किम् अनुवर्तते तद् कथयति इति ह्रस्वश्च इत्यतः ह्रस्वः इत्यनुवर्तते। ततः ह्रस्वः इत्यस्य अनुवृत्तिः भवति। अत्र अनुवृत्त्यादिकं सर्वमपि विशेषं वयं विस्तरेण अग्रिमसूत्रे पठिष्यामः। अद्यतनपाठे तावत्
एतावानेव विशेषः अत्र भवति। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 58 पाठः अथवा 58 पाठः अथवा 58तमः पाठः अथवा 58तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।